श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे षट्त्रिंशः सर्गः। हनुमद्वरप्राप्तिः। ततः पितामहं दृष्ट्वा वायुः पुत्रवधार्दितः शिशुकं तं समादाय उत्तस्थौ धातुरग्रतः। चलत्कुण्डलमौलिश्रक् तपनीयविभूषणः पादयोः न्यपतद्वायुः त्रिरुपस्थाय वेधसे। तं तु वेदविदातेन लम्बाभरणशोभिना वायुम् उत्थाप्य हस्तेन शिशुं तं परिमृष्टवान्। स्पृष्टमात्रस्ततः सोऽथ सलीलं पद्मयोनिना जलसिक्तं यथा सस्यं पुनर्जीवितमाप्तवान्। प्राणवन्तम् इमं दृष्ट्वा प्राणो गन्धर्वो मुदा चचार सर्वभूतेषु सन्निरुद्धं यथा पुरा। मरुद्रोधाद्विनिर्मुक्ताः ताः प्रजामुदिता भवन् शीतदाहविनिर्मुक्ताः पद्मिन्य इव साम्बुजाः। ततस्त्रियुग्मस्त्रिककुतु त्रिधामा त्रिदशार्चितः उवाच देवता ब्रह्मा मारुतप्रियकाम्यया। भो महेन्द्रेश वरुणा प्रजेश्वर धनेश्वराः जानतामपि वः सर्वं वक्ष्यामि श्रूयतां हितम्। अनेन शिशुना कार्यं कर्तव्यं वो भविष्यति तद्वदध्वं वरान् सर्वे मारुतस्यास्य तुष्टये। ततः सहस्रनयनः प्रीतियुक्तः शुभाननः कुशेशयमयीं मालाम् उत्क्षिप्येदं वचो ब्रवीत्। मत्करोत्सृष्टवज्रेण हनुरस्य यथा हतः नाम्ना वै कपिशार्दूलः भविता हनुमानिति। अहमस्य प्रदास्यामि परमं वरमद्भुतम् इतः प्रभृति वज्रस्य ममावध्यो भविष्यति। मार्तण्डस्त्वब्रवीत् तत्र भगवान् तिमिरापः तेजसोऽस्य मदीयस्य ददामि शतिकां कलाम्। यदा तु शास्त्राण्यध्येतुं शक्तिरस्य भविष्यति तदास्य शास्त्रं दास्यामि येन वाग्मी भविष्यति। न चास्य भविता कश्चित् सदृशः शास्त्रदर्शने। वरुणश्च वरं प्रादात् नास्य मृत्युर्भविष्यति वर्षायुतशतेनापि मत्पाशादुदकादपि। यमो दण्डादवध्यत्वम् अरोगत्वं च नित्यशः वरं ददामि सन्तुष्टः अविषादं च संयुगे। गदेयं मामिका चैनं संयुगेन वधिष्यति इत्येवं वरदः प्राह तदा ह्येकाक्षि पिङ्गळः। मत्तो मदायुधानाञ्च
न वध्योऽयं भविष्यति इत्येवं शङ्करेणापि दत्तोऽस्य परमो वरः। सर्वेषां ब्रह्मदण्डानाम् अवध्योऽयं भविष्यति दीर्घायुश्च महात्मा च इति ब्रह्मा ब्रवीद्वचः। विश्वकर्मा च दुष्ट्वैनं बालसूर्योपमं शिशुं शिल्पिनां प्रवरः प्रादात् वरमस्य महामतिः। मत्कृतानि च शस्त्राणि यानि दिव्यानि संयुगे तैरवध्यत्वमापन्नः चिरजीवी भविष्यति। ततः सुराणां तु वरैः दृष्ट्वा ह्येनम् अलङ्कृतं चतुर्मुखस्तुष्टमनाः वायुमाह जगद्गुरुः। अमित्राणां भयकरः मित्राणाम् अभयङ्करः अजेयो भविता पुत्रः तव मारुतमारुतिः। कामरूपः कामचारी कामगः प्लवतां वरः भवत्यव्याहतगतिः कीर्तिमांश्च भविष्यति। रावणोत्सादनार्थानि रामप्रियकराणि च रोमहर्षकराण्येषः कर्ता कर्माणि संयुगे। एवमुक्त्वा तमामन्त्र्य मारुतं त्वमरैः सह यथागतं ययुः सर्वे पितामहपुरोगमाः। सोऽपि गन्धर्वः पुत्रं प्रगृह्य गृहमानयत् अञ्जनायास्तदा चख्यौ वरदत्तं विनिर्गतः। प्राप्य रामवरानेशः वरदानसमन्वितः बलेनात्मनि संस्थेन सोऽपूर्यत यथार्णवः। तरसा पूर्यमाणोऽपि तदा वानरपुङ्गवः आश्रमेषु महर्षीणाम् अपराध्यति निर्भयः। सृग्भाण्डान्यग्निहोत्रं च वल्कलाजिनसञ्चयान् भग्नविच्छिन्नविध्वस्तान् संशान्तानां करोत्ययम्। एवं विधानि कर्माणि प्रावर्तत महाबलः सर्वेषां ब्रह्मदण्डानाम् अवध्यः शम्भुना कृतः। जानन्त ऋषयस्तं वै क्षमन्ते तस्य शक्तितः यथा केसरिणा त्वेषः वायुना सोऽञ्जनासुतः प्रतिषिद्धोऽपि मर्यादां लङ्घयत्येव वानरः। ततो महर्षयः क्रुद्धाः भृग्वङ्गिरसवंशजाः सेपुरेनं रघुश्रेष्ठ नातिक्रुद्धातिमन्यवः। बाधसे यत् समाश्रित्य बलमस्मान् प्लवङ्गमा तद्दीर्घकालं वेत्तासि नास्माकं शापमोहितः। यदा ते स्मार्यते कीर्तिः तदा ते वर्धते बलम्। ततः सहृततेजौजाः महर्षिवचनौजसा येषोश्रमाणि तान्येव मृदुभावं गतोचरत्।
अदर्क्षरजसो नाम वालिसुग्रीवयोः पिता सर्ववानरराजासीत् तेजसा भास्करप्रभः स च राज्यं चिरं कृत्वा वानराणां हरीश्वरः स च रुक्षरजा नाम कालधर्मेण संगतः तस्मिन्नस्तमिते चाथ मन्त्रिभिर्मन्त्रकोविदैः पित्र्ये पदे कृतो वाली सुग्रीवो वालिनः पदे सुग्रीवेण समं त्वस्य अद्वैधं छिद्रवर्जितम् आबाल्यं सख्यमभवत् अनिलस्याग्निना यथा येष शापवशादेव न वेद बलमात्मनः वालिसुग्रीवयोर्वैरं यदा रामसमुत्थितम् न ह्येष रामसुग्रीवः भ्राम्यमाणोऽपि वालिना देव जानाति न ह्येषः बलमात्मनि मारुतिः ऋषिशापाहृतबलः तदैष कपिसत्तमः सिंहः कुञ्जररुद्धो वा आस्थितः सहितो रणे पराक्रमोत्साहमतिप्रतापसौशील्यमाधुर्यनयानयैश्च गाम्भीर्यचातुर्यसुवीर्यधैर्यैः हनूमतः कोऽभ्यधिकोऽस्ति लोके असौ पुनर्व्याकरणं ग्रहीष्यन् सूर्योन्मुखः प्रष्टुमनाः कपीन्द्रः उद्यद्गिरेरस्तगिरिं जगाम ग्रन्थं महद्धारयन् अप्रमेयः ससूत्रवृत्त्यर्थपदं महार्थं ससङ्ग्रहं साध्यति वै कपीन्द्रः न ह्यस्य कश्चित् सदृशोऽस्ति शास्त्रे वैशारदे छन्दगतौ तथैव सर्वासु विद्यासु तपोविधाने प्रस्पर्धते यो हि गुरुं सुराणां सोऽयं नवव्याकरणार्थवेत्ता ब्रह्मा भविष्यत्यपि ते प्रसादात् प्रवीविविक्षोरिव सागरस्य लोकान् दिधक्षोरिव पावकस्य युगक्षये ह्येव यथान्तकस्य हनूमतः स्थास्यति कः पुरस्तात् येषेव चान्ये च महाकपीन्द्राः सुग्रीवमैन्दद्विविधाः सनीलाः सतारतारेयनलाः सरम्भाः त्वत्कारणाद्रामसुरैः सृष्टाः तदेतत् कथितं सर्वं यन्मां त्वं परिपृच्छसि हनूमतो बालभावे कर्मैतत् कथितं मया श्रुत्वागस्त्यस्य कथितं रामः सौमित्रिरेव च विस्मयं परमं जग्मुः वानरा राक्षसैः सह अगस्त्यस्त्वब्रवीद्रामं सर्वमेतच्छ्रुतं त्वया दृष्टः सम्भाषितश्चासि राम गच्छामहे वयम् श्रुत्वैतद्राघवो वाक्यम् अगस्त्यस्योग्रतेजसः प्राञ्जलिः प्रणतश्चापि महर्षिम् इदमब्रवीत्
अद्य मे देवता हृष्टाः पितरः प्रपितामहाः युष्माकं दर्शनादेव नित्यं तुष्टाः सबान्धवाः विज्ञाप्यन्तु ममैतद्धि तद्वदाम्यागतस्पृहः तद्भवद्भिर्मम कृते कर्तव्यम् अनुकम्पया पौरजानपदान् स्थाप्य स्वकार्येष्वहमागतः क्रतूनेव करिष्यामि प्रभावाद्भवतां सताम् सदस्या मम यज्ञेषु भवन्तो नित्यमेव ततो भविष्यथ महावीर्याः ममानुग्रहकाङ्क्षिणः अहं युष्मान् समाश्रित्य तपो निर्धूतकल्मषान् अनुगृहीतः पितृभिः भविष्यामि सुनिर्वृतः तदागन्तव्यमनिशं भवद्भिरिह सङ्गतैः अगस्त्याद्यास्तु तच्छ्रुत्वा ऋषयः संसितौ रताः एवमस्विदितं चोक्त्वा प्रयातुम् उपचक्रमुः एवमुक्त्वा गताः सर्वे ऋषयस्ते यथागतं राघवश्च तमेवार्थं चिन्तयामास विस्मितः ततोस्तं भास्करे याते विसृज्य नृपवानरान् सन्ध्याम् उपास्य विधिवत् तदा नरवरोत्तमः प्रवृत्तायां रजन्यां तु सोऽन्तःपुरचरोऽभवत् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 36 सर्गः।